Subscribe to Jainism 101 for daily wisdom, festivals, and community. नमो अरहंताणं नमो सिद्धाणं नमो आदिनां नमो पुच्छायां मोक्षमार्गस्य नेतारं कर्मभूतदां स्नातारं विश्वतत्त्वानां वन्दे तद्गुणगं सम्यक् दर्शनज्ञानचारित्राणि मोक्षमार्ग तत्त्वार्थश्रद्धानं सम्यक् दर्शनं तन्निसर्गा तदिगमात् जीवा जीवास्तव बंध संवर निर्जरा मोक्षास्त नाम स्थापना द्रव्य भावतस्तन्यास प्रमाण नयैरधिगम निर्देश स्वामित्व साधनाधिकरण स्थिति विधान तत्संख्या क्षेत्र स्पर्शन कालांतर भावाल्प भवत्वै मति श्रुतावधि मनः पर्यय केवलानि तत्प्रमाणे आद्यै परोक्ष प्रत्यक्ष मन्य मति की स्मृति संज्ञा चिंता विनिबोध इत्यनर्थांतरम् तदिन्द्रियानिन्द्रिय निमित्तम् अवग्रहे भावाय धारणा बहुविध क्षिप्तानि स्मृतानि श्रुवाणाम् इतराणाम् अर्थस्य व्यञ्जनस्य अवग्रह न चक्षुरनिन्द्रियार्थम् श्रुतम् मतिपूर्वम् व्यनेकद्वादशभ्युतम् भवप्रत्ययोवधिर्देवनारकाणाम् क्षयोपशमनिमित्तः षड्विकल्पः शीर्षाणाम् ऋजु विपुलमति मनः पर्ययः विशुद्ध प्रतिपाताभ्याम् तद्विशेषः विशुद्धि क्षेत्र स्वामी विषयेभ्यो वधि मनः पर्ययः मतिश्रुतयोर्निबन्धो द्रव्येष्व सर्वपर्यायेषु रुपीष्ववधि तदनन्तभागे मनः पर्ययस्य सर्वद्रव्यपर्यायेषु एकादीनि आद्यानि युगपदे कस्मिन्नापि कुरुभ्यो मतिश्रुतावधयो विपर्ययश्च सदसतोरविशेषाद्य वृक्षोपलब्धे उन्मत्तवत् नैगम संग्रह व्यवहार ऋतुसूत्र शब्द समवेरूढैवं भूता नयाः इति तत्त्वार्थाधिगमे मोक्षशास्त्रे प्रथमोऽध्यायः।